हरि ओम श्री गुरुभ्यो नमः। Let's start with the Dhyana Shloka. नारायणं सुरगुरुं जगदेकनाथं भक्तप्रियं सकललोकनमस्कृतं च त्रैगुण्यवर्जितमजं विभुमाद्यमीशं वन्दे भवघ्नम् अमरासुरसिद्धवन्द्यम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरये। Let's start with verses 21 to 30. निराशीर्यतचित्तात्मा निराशीर्यतचित्तात्मा त्यक्तसर्वपरिग्रहः त्यक्तसर्वपरिग्रहः शारीरं केवलं कर्म शारीरं केवलं कर्म। Please mute. I think it is only Neetaji is going to repeat, and all others please mute. शारीरं केवलं कर्म शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् कुर्वन्नाप्नोति किल्बिषम् निराशीर्यतचित्तात्मा त्यक्तसर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम्। निराशीर्यतचित्तात्मा युक्त्यक्तसर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम्। यदृच्छालाभसन्तुष्टः यदृच्छालाभसन्तुष्टः द्वन्द्वातीतो विमत्सरः द्वन्द्वातीतो विमत्सरः समस्सिद्धावसिद्धौ च समस्सिद्धावसिद्धौ च कृत्वापि न निबध्यते कृत्वापि न निबध्यते। यदृच्छालाभसन्तुष्टः द्वन्द्वातीतो विमत्सरः समस्सिद्धावसिद्धौ च कृत्वापि न निबध्यते। यदृच्छालाभसन्तुष्टः द्वन्द्वातीतो विमत्सरः समस्सिद्धावसिद्धौ च कृत्वापि न निबध्यते। गतसङ्गस्य मुक्तस्य गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म यज्ञायाचरतः कर्म समग्रं प्रविलीयते समग्रं प्रविलीयते। गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते। गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते। ब्रह्मार्पणं ब्रह्महविः। ब्रह्मार्पणं ब्रह्महविः। ब्रह्माग्नौ ब्रह्मणाहुतम्। ब्रह्माग्नौ ब्रह्मणाहुतम्। ब्रह्मैव तेन गन्तव्यम्। ब्रह्मैव तेन गन्तव्यम्। ब्रह्मकर्म समाधिना। ब्रह्मकर्म समाधिना। ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतम् ब्रह्मैव तेन गन्तव्यम् ब्रह्मकर्म समाधिना। ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतम् ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना। दैवमेवापरे यज्ञम्। दैवमेवापरे यज्ञम्। योगिनः पर्युपासते। योगिनः पर्युपासते। ब्रह्माग्नावपरे यज्ञम्। ब्रह्माग्नावपरे यज्ञम्। यज्ञेनैवोपजुह्वति। यज्ञेनैवोपजुह्वति। दैवमेवापरे यज्ञं योगिनः पर्युपासते। ब्रह्माग्नावपरे यज्ञं यज्ञेनैवोपजुह्वति। दैवमेवापरे यज्ञं योगिनः पर्युपासते। ब्रह्माग्नावपरे यज्ञं यज्ञेनैवोपजुह्वति। श्रोत्रादीनिन्द्रियाण्यन्ये। श्रोत्रादीनिन्द्रियाण्यन्ये। संयमाग्निषु जुह्वति। संयमाग्निषु जुह्वति। शब्दादीन् विषयानन्ये। शब्दादीन् विषयानन्ये। इन्द्रियाग्निषु जुह्वति। इन्द्रियाग्निषु जुह्वति। श्रोत्रादीनिन्द्रियाण्यन्ये संयमाग्निषु जुह्वति। शब्दादीन् विषयानन्ये इन्द्रियाग्निषु जुह्वति। श्रोत्रादीनीन्द्रियाण्यन्ये संयमाग्निषु जुह्वति। शब्दादीन् विषयानन्ये इन्द्रियाग्निषु जुह्वति। सर्वाणीन्द्रियकर्माणि। सर्वाणीन्द्रियकर्माणि। प्राणकर्माणि चापरे। प्राणकर्माणि चापरे। आत्मसंयमयोगाग्नौ। आत्मसंयमयोगाग्नौ। जुह्वति ज्ञानदीपिते। जुह्वति ज्ञानदीपिते। सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते। सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते। द्रव्ययज्ञास्तपो यज्ञाः। द्रव्ययज्ञास्तपो यज्ञाः। योगयज्ञास्तथा परे। योगयज्ञास्तथा परे। स्वाध्यायज्ञानयज्ञाश्च। स्वाध्यायज्ञानयज्ञाश्च। यतयः संशितौ व्रताः। यतयः संशितव्रताः। द्रव्ययज्ञास्तपो यज्ञाः योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च यतयः संशितौ व्रताः। द्रव्ययज्ञास्तपो यज्ञाः योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च यतयः संशितव्रताः। अपाने जुह्वति प्राणम्। अपाने जुह्वति प्राणम्। प्राणेऽपानं तथा परे। प्राणेऽपानं तथा परे। प्राणापानगतिरुद्ध्वा। प्राणापानगतिरुद्ध्वा। प्राणायामपरायणाः। प्राणायामपरायणाः। अपाने जुह्वति प्राणम् प्राणेऽपानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः। अपाने जुह्वति प्राणं प्राणेऽपानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः। अपरे नियताहाराः। अपरे नियताहाराः। प्राणान् प्राणेषु जुह्वति। प्राणान् प्राणेषु जुह्वति। सर्वेऽप्येते यज्ञविदः। सर्वेऽप्येते यज्ञविदः। यज्ञक्षपितकल्मषाः। यज्ञक्षपितकल्मषाः। अपरे नियताहाराः प्राणान् प्राणेषु जुह्वति। सर्वेऽप्येते यज्ञविदः यज्ञक्षपितकल्मषाः। अपरे नियताहाराः प्राणान् प्राणेषु जुह्वति। सर्वेऽप्येते यज्ञविदः। क्षपितकल्मषाः। Thank you, Neetaji. Shri Krishna. So any doubts in these shlokas? Any pronunciation doubts? Sorry, yeah, I had one. So you know the Juvyati. Juhvati, yeah. So you say the ver first or the her No, first? her first. Juhvati. Juhvati. Okay. Thank you. So any other? Okay, now let's go to practice. Jamunaji is volunteering for shlokas 11 to 20. Hare Krishna. ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम्। मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। काङ्क्षन्तः कर्मणं सिद्धिं यजन्त इह देवताः। क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा। चातुर्वर्ण्यं मया सृष्टं गुणकर्मविभागशः। तस्य कर्तारमपि मान् विद्यकर्तारमव्ययम्। न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा। इति मां योऽभिजानाति कर्मभिर्न स बध्यते। एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः। कुरु कर्मैव तस्मात् त्वं पूर्वैः पूर्वतरं कृतुम्। किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः। तत्ते कर्म प्रवक्ष्यामि यज्ञात् मोक्षशेषुभात्। कर्मण्ये ह्यपि बोधव्यं बोधव्यं च विकर्मणः। अकर्मणश्च बोधव्यं गहना कर्मणो गतिः। कर्मण्यस्य च पश्य कर्मण्यः कर्म यः पश्येत्। कर्मण्यः कर्म यः पश्चेत् अकर्मणि च कर्म सः। स बुद्धिमान् मनुष्येषु स युक्तः कृष्णकर्मकृत्। यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः। ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितं बुधाः। त्वक्त्या कर्मफलासङ्गं नित्यपृष्टो निराश्रयः। नित्यतृप्तो निराश्रयः। सॉरी, नित्यतृप्तो निराश्रयः। कर्मण्यभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः। Yeah, that was wonderful, yeah, Jamunaji. Only that shloka 18, it's sayuktah kritsna karma krit. Sayuktah kritsna Kritsna. Kritsna. Sayuktah kritsna karma krit. Yeah, that's nice. Very nice. So let's go with the today's shlokas. Yeah. So anybody wants to start with 21? I can start. Nirashiryat chittatma. त्यक्तसर्वपरिग्रहः शरीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम्। Yeah. यदृच्छालाभसन्तुष्टः द्वन्द्वातीतो विमत्सरः समः सिद्धावसिद्धौ च कृत्वापि न निबध्यते। 23. Any volunteers? Shall I read? Yeah, yes, please. Yeah. 20. गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते। Very nice. ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नो ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना। Beautiful. Yeah. दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माग्नावपरे यज्ञं यज्ञेनैवोपजुह्वति। Very nice. श्रोत्रादीनिन्द्रियाण्यन्ये संयमाग्निषु जुह्वति शब्दादीन् विषयानन्य इन्द्रियाग्निषु जुह्वति। 27. सर्वाणि इन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते। Sampada ji, you can do one. Yeah. Yeah, okay. Yes. द्रव्ययज्ञास्तपो यज्ञः योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाच्च यतया संशितव्रतः। अपाने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः। Shall I read? Yeah, yes, please, please, Sheila ji. No, somebody is already telling, no? It's okay. No, please go ahead. अपरे नियताहाराः प्राणान् प्राणेषु जुह्वति सर्वेऽप्येते यज्ञविदः यज्ञक्षपितकल्मषाः। Yeah, thank you. So any doubts in this? So please put your any volunteer in the group for the next week. And let's close this session and join for the Gita Chintana. Thank you.